सन्यासी च योगी च न निरग्निर्न चक्रिया यम सन्यासमिति प्राहुः योगं तं विद्धि पांडवा न ह्य सन्यस्त संकल्प योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव समः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसंकल्पसन्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेद् आत्मैव ह्यात्मनो बिन्दुः आत्मैव रिपुरात्मनः बिन्दुरात्मात्मनस्तस्य येनात्मैवात्मनाजिदः अनात्मनस्तु शत्रुत्वे वर्तेदात्मैव शत्रुवद् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानावमानयो ज्ञानविज्ञानतृप्तात्मा कूढस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चन सुहृन्मित्रायुदासीना मध्यस्तद्वेष्यबिन्दुषु स्वादुष्वबीजपापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं जहसि स्थितः एकाकी यदचित्तात्मा निराशीरपरिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नादिनीचं चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्या योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्न जलं स्थिरः संप्रेक्ष्य नासिकाग्रं स्वं
दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीद मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चादिस्वप्नशीलस्य जाग्रतो नैव चार्जुनाम् युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवादस्तः निङ्गते सोपमा स्मृता योगिनो यदचित्तस्य युञ्जतो योगमात्मनः यत्रो परमदे चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुगमात्यन्तिकं यत्तद् बुद्धिग्राह्यमदीन्द्रियं वेत्ति यत्र न चैवायं तिदश्चलति तत्त्वदः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगा वियोगं योगसंनिधम् स निश्चयेन योक्तव्यः योगो निर्विन्नचेतसाम् सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वानशेषतः मनःसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेद् बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेद् यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्यैतद् आत्मन्येव वशं नयेद् प्रशान्तमानसं ह्येनं योगिनं सुखमुत्तमम् उभैरिशान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानम् योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्तमात्मानम् सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र
सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वधा वर्तमानो वि स योगी मयि वर्तते आत्मोवम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मदः अर्जुन उवाच योयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वास्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाधिबलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्देय वैराग्येन च गृह्यते असंयतात्मना योगः दुष्प्राव इति मे मदि वश्यात्मना तु यतदा शक्यो वाप्तुमुपायतः अर्जुन उवाच अयदि श्रद्धयोपेतः योगाचलितमानसः अप्राप्य योगसंसिद्धिं काङ्गेदिं कृष्ण गच्छति कच्चिन्नोभयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपथि एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यसंशयस्यास्य चेत्ता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्रा विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तादगच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समः शुचीनां श्रीमदाङ्गेहे योगप्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभदरम् लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूय संसिद्धौ कुरु नन्दनां पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि स जिज्ञासुरपि योगस्य शब्दब्रह्मादिवर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो यादि परां गतिम्
तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मदोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समेयुक्ततमो मदः हरि ओं तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम षष्ठोऽध्यायः हरि ओं तत्सत्